श्रीविष्णुशयनस्तोत्रम्। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनम्। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहं। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनम्। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहं। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय। सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनम्। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनम्। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनम्। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनम्। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनम्। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च। तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः। तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं। तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहं। शयनं विष्णुदेवस्य कालसार्थक्यदायकं। सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं। मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः। यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः। तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं। तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहं। शयनं विष्णुदेवस्य कालसार्थक्यदायकं। सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं। मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः। यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः। तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुम्। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुम्। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुम्। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतो प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं। तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः। तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतु प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं। तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः। तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं कर्मबन्धविनाशाय स्तोत्रं मे भवतु प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं। तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहम्। शयनं विष्णुदेवस्य। कालसार्थक्यदायकं सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं। मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे। प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः। यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः। तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं। कर्मबन्धविनाशाय स्तोत्रं मे भवतु प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं। तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहं। शयनं विष्णुदेवस्य कालसार्थक्यदायकं। सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं। मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे। प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः। यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः। तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं। कर्मबन्धविनाशाय स्तोत्रं मे भवतु प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं। तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहं। शयनं विष्णुदेवस्य कालसार्थक्यदायकं। सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ। श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं। मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे। प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः। यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः। तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं। कर्मबन्धविनाशाय स्तोत्रं मे भवतु प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं। तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहं। शयनं विष्णुदेवस्य कालसार्थक्यदायकं। सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेतु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। शयनं विष्णुनाथस्य जगतः सुखकारकं। मम दोषं प्रशमय सदा रक्षां कुरुष्व मे। नमस्ते पुण्डरीकाक्ष नमस्ते भुवनाधिप। शयनं ते स्मराम्यद्य यत्र श्रेयः सनातनं। शेषशय्याभिरामाय लक्ष्मीसंयुक्तचेतसे। प्रभवे जगतां नाथाय नमः शान्त्यै नमो नमः। चातुर्मास्ये विशेषेण शान्तिकाम्येन मानवः। यः पठे स्तोत्रमेतच्च तस्य नश्यति पातकाः। निःश्वासे यत्र ब्रह्माण्डं विश्रामं यान्ति देवताः। तं विष्णुं शयनं यान्तं सदा वन्दे मम प्रभुं। विष्णोः शयनसन्देशो पुण्यं कल्याणकारकं। कर्मबन्धविनाशाय स्तोत्रं मे भवतु प्रियं। यस्य स्मरणमात्रेण दुःखशान्तिर्भवेद्ध्रुवं। तं विष्णुं शयनस्थितं भक्त्या नित्यं नमाम्यहं। शयनं विष्णुदेवस्य कालसार्थक्यदायकं। सप्तजन्मकृतं पापं पाठेनैव विनश्यति। लक्ष्मीनाथ जगन्नाथ श्रीपते शरणं मम। शयनं ते स्मराम्यद्य सर्वरोगनिवारणं। दशदिक्पालसङ्घाता नम्राः सन्ति तवाग्रतः। शयनं ते प्रणम्याहं मोक्षमार्गं प्रयच्छ मे। इदं स्तोत्रं हरिः शय्यां यो जपेत्तु विशेषतः। धनं धान्यं सुखं कीर्तिं स प्राप्नोति न संशयः। श्रीविष्णुशयनस्तोत्रं श्रीमन्महाविष्णोऽर्पणमस्तु।